ಶ್ರೀಮದ್ ರಾಮಾಯಣ ಸುಂದರಕಾಂಡ ಚತುರ್ತ್ರಿಂಶಃ ಸರ್ಗಃ ರಾವಣಶಂಕಾ ನಿವಾರಣಂ ತಸ್ಯಾಸ್ತದ್ವಚನಂ ಶ್ರುತ್ವಾ ಹನುಮಾನ್ ಹರಿಯೂಥಪಃ ದುಃಖಾಭಿಭೂತಾಯಾಃ ಸಾಂತಮುತ್ತರಮಬ್ರವೀತ್ ಅಹಂ ರಾಮಸ್ಯ ಸಂದೇಶಾದ್ದೇವಿ ದೂತಸ್ತವಾಗತಃ ವೈದೇಹಿ ಕುಶಲೀ ರಾಮಸ್ತ್ವಾಂ ಚ ಕೌಶಲಮಬ್ರವೀತ್ ಯೋ ಬ್ರಾಹ್ಮಸ್ತ್ರಂ ವೇದಾಂಶ್ಚ ವೇದವಿದಾಂಬರಃ ಸತ್ವಾಂ ದಾಶರಥಿ ರಾಮೋ ದೇವಿ ಕೌಶಲಮಬ್ರವೀತ್ ಲಕ್ಷ್ಮಣಶ್ಚ ಮಹಾತೇಜಾ ಭರ್ತುಸ್ತೇನುಚರಃ ಪ್ರಿಯಃ ಕೃತವಾನ್ ಶೋಕಸಂತಪ್ತಃ ಶಿರಸಾ ತೇಭಿವಾದನಂ ಸಾತಯೋಃ ಕುಶಲಂ ದೇವಿ ನಿಶಮ್ಯ ನರಸಿಂಹಯೋಃ ಪ್ರೀತಿ ಸಂಹೃಷ್ಟ ಸರ್ವಾಂಗೀ ಹನುಮಂತಮಥಾಬ್ರವೀತ್ ಕಲ್ಯಾಣೀ ಬತ ಗಾಥೇಯಂ ಲೌಕಿಕೀ ಪ್ರತಿಭಾತಿ ಮೇ ಏತಿ ಜೀವಂತಮಾನಂದೋ ನರಂ ವರ್ಷಶತಾದಪಿ ತಯಾ ಸಮಾಗತೆ ತಸ್ಮಿನ್ ಪ್ರೀತಿರುತ್ಪಾದಿತಾದ್ಭುತ ಪರಸ್ಪರೇಣ ಚಾಲಾಪಂ ವಿಶ್ವಸ್ತೌ ಪ್ರಚಕ್ರತುಃ ತಸ್ಯಾ ತದ್ವಚನಂ ಶ್ರುತ್ವಾ ಹನುಮಾನ್ ಹರಿಯೂಥಪಃ ಸೀತಾಯಾಃ ಶೋಕದೀನಾಯಾಃ ಸಮೀಪಮುಪಚಕ್ರಮೆ ಯಥಾ ಸಮೀಪಂ ಸ ಹನುಮಾನುಪಸರ್ಪತಿ ತಥಾ ರಾವಣಂ ಸಾತಂ ಸೀತಾ ಪರಿಶಂಕತೆ ಅಹೋ ದಿಗ್ಧುಷ್ಕೃತಮಿದಂ ಕಥಿತಂ ಹಿ ಯದಸ್ಯ ಮೇ ರೂಪಾಂತರಮುಪಾಗಮ್ಯ ಸ ಏವಾಯಂ ಹಿ ರಾವಣಃ ತಾಮಶೋಕಸ್ಯ ಶಾಖಾಂ ಸಾ ವಿಮುಕ್ತ್ವಾ ಶೋಕಕರ್ಷಿತಾ ತಸ್ಯಾಮೇವಾನುವದ್ಯಾಂಗೀ ಧರಣ್ಯಾಂ ಸಮುಪಾವಿಶತ್ ಹನುಮಾನಪಿ ದುಃಖಾರ್ತಂ ತಾಂ ದೃಷ್ಟ್ವಾ ಭಯಮೋಹಿತಾಂ ಅವಂದತ ಮಹಾಬಾಹುಸ್ತತಸ್ತಾಂ ಜನಕಾತ್ಮಜಾಂ ಸ ಚೈನಂ ಭಯವಿತ್ರಸ್ತಾ ಭೂಯೋ ನೈವಾಭ್ಯುದೈಕ್ಷತ ತಂ ದೃಷ್ಟ್ವಾ ವಂದಮಾನಂ ತು ಸೀತಾ ಶಶಿನಿಭಾನನಾ ಅಬ್ರವೀದೀರ್ಘಮುಚ್ಛ್ವಸ್ತ್ವ ವಾನರಂ ಮಧುರಸ್ವರ ಮಾಯಾಂ ಪ್ರವಿಷ್ಟೋ ಮಾಯಾವಿ ಯದಿ ತ್ವಂ ರಾವಣಃ ಸ್ವಯಂ ಉತ್ಪಾದಯಸಿ ಮೇ ಭೂಯಃ ಸಂತಾಪಂ ತನ್ನ ಶೋಭನಂ ಸ್ವಂ ಪರಿತ್ಯಜ್ಯ ರೂಪಂ ಯಂ ಪರಿವ್ರಾಜಕರೂಪಧೃತ್ ಜನಸ್ಥಾನೇ ಮಯಾ ದೃಷ್ಟಸ್ತ್ವಂ ಏವಾಸಿ ರಾವಣಃ ಉಪವಾಸಕೃಶಾಂ ದೀನಾಂ ಕಾಮರೂಪನಿಶಾಚರ ಸಂತಾಪಯಸಿ ಮಾಂ ಭೂಯಃ ಸಂತಪ್ತಾಂ ತನ್ನ ಶೋಭನಂ ಅಥವಾ ನೈತದೇವಂ ಹಿ ಯನ್ಮಯಾ ಪರಿಶಂಕಿತಂ ಮನಸೋ ಹಿ ಮಮ ಪ್ರೀತಿರುತ್ಪನ್ನಾ ತವ ದರ್ಶನಾತ್ ಯದಿ ರಾಮಸ್ಯ ದೂತಸ್ತ್ವಂ ಆಗತೋ ಭದ್ರಮಸ್ತು ತೇ ಪೃಚ್ಛಾಮಿ ತ್ವಾಂ ಹರಿಶ್ರೇಷ್ಠಾ ಪ್ರಿಯ ರಾಮ ಕಥಾ ಹಿ ಮೇ ಗುಣಾನ್ ರಾಮಸ್ಯ ಕಥಯಾ ಪ್ರಿಯಸ್ಯ ಮಮ ವಾನರ ಚಿತ್ತಂ ಹರಸಿ ಮೇ ಸೌಮ್ಯಾ ನದೀಕೂಲಂ ಯಥಾರಯಃ ಅಹೋ ಸ್ವಪ್ನಸ್ಯ ಸುಖತಾಯಾಹಮೇವಂ ಚಿರಾಹೃತ ಪ್ರೇಷಿತಂ ನಾಮ ಪಶ್ಯಾಮಿ ರಾಘವೇಣ ವನೌಕಸಂ ಸ್ವಪ್ನೇಪಿ ಯದ್ಯಹಂ ವೀರಂ ರಾಘವಂ ಸಹ ಲಕ್ಷ್ಮಣಂ ಪಶ್ಯೇಯಂ ನಾವಸೀದೇಯಂ ಸ್ವಪ್ನೋಪಿ ಮಮ ಮತ್ಸರಿ ನಾಹಂ ಸ್ವಪ್ನಮಿಮಂ ಮನ್ಯೆ ಸ್ವಪ್ನೆ ದೃಷ್ಟ್ವಾ ಹಿ ವಾನರಂ ನ ಶಕ್ಯೋಭ್ಯುದಯಃ ಪ್ರಾಪ್ತುಂ ಪ್ರಾಪ್ತಶ್ಚಾಭ್ಯುದಯೋ ಮಮ ಕಿಂ ನೋ ಸ್ಯಾಚ್ಚಿತ್ತಮೋಹೋಯಂ ಭವೇದ್ವಾತಗತಿಸ್ತ್ವಯಂ ಉನ್ಮಾದಜೋ ವಿಕಾರೋ ವಾ ಸ್ಯಾದಿಯಂ ಮೃಗತೃಷ್ಣಿಕಾ ಅಥವಾ ನಾಯಮನ್ಮಾದೋ
मोहोऽप्यन्मादलक्षणः सम्बुध्येश्चाहमात्मानं मिमं चापि वनौकसम् इत्येवं बहुधा सीता सम्प्रधार्य बलाबलं रक्षसां कामरूपस्त्वान्मेनेष्टं राक्षसाधिपम् एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहारथ वानरं जनकार्तज सीतायाश्चिन्तितं बुद्ध्वा हनुमान्मारुतात्मजः श्रोत्रानुकूलैर्वचनैस्तदा तां सम्प्रहर्षयत् आदित्यैव तेजस्वी लोककान्तः शशी यथा राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाग्देवो वाचस्पतिर्यथा रूपवान् शुभगः श्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधः प्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायमवष्टब्धो यस्य लोको महात्मनः अपकृष्याश्रमपदान् मृगरूपेण राघवं शून्ये येनापनीतासि तस्य द्रक्ष्यसि यत्फलं न चिराद्रावणं सङ्ख्येयो वधिष्यति वीर्यवान् रोषप्रयुक्तैरिषुभिर्ज्वलद्भिरिव पावकैः तेनाहं प्रेषितो दूतस्तत्सकाशमिहागतः तद्वियोगेन दुःखार्तः स त्वां कौशलमब्रवीत् लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः स त्वां कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानां स त्वां कौशलमब्रवीत् नित्यं स्मरति ते रामः स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेही राक्षसी वशमागता न चिराद्रक्षसे रामं लक्ष्मणं च महाबलं मध्ये वानरकोटीनां सुग्रीवां चामितौजसम् अहं सुग्रीवसचिवो हनुमन्नाम वानरः प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिं कृत्वा मूर्ध्निपदन्यासं रावणस्य दुरात्मनः त्वां द्रष्टुमुपयातोऽहं समाश्रित्य पराक्रमं नाहमस्मि तथा देवी यथा मामवगच्छसि विशङ्का त्यज्यतामेषां श्रद्धत्स्वामदतो मम ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकेय आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रावणशङ्कानिवारणं नाम 34 सर्गः अथ 35 सर्गः विश्वासोत्पादनम् तां तु रामकथां श्रुत्वा वैदेही वानरर्षभवत् उवाचा वचनं सौम्यमिदं मधुरया गिरा क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानरा तानि भूयः समाचक्ष्वा न मां शोकः समाविशेत् कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं कथमोरो कथं बाहु लक्ष्मणस्य च शंसमे एवमुक्तस्तु वैदेह्या हनुमान् पवनात्मजः ततो रामं यथा तत्त्वम् आख्यातुमुपचक्रमे जानन्ती बतद्दिष्ट्या मां वैदेही परिपृच्छसि भर्तुः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षी वदतः शृणुतानि मे रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे तेजसादित्यसङ्काशः क्षमया पृथिवी समः
बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः रामो भामिनि लोकेऽस्मिंश्चातुर्वर्णस्य रक्षिता मर्यादानां च लोकस्य कर्ताकार इता च सः अर्चिष्मानर्चितो नित्यं ब्रह्मचर्यव्रते स्थितः साधूनामुपकारग्नः प्रचारग्नश्च कर्मणान् राजविद्याविनीतश्च ब्राह्मणानामुपासिता श्रुतवान् शीलसम्पन्नो विनीतश्च परन्तपः यजुर्वेदविनीतश्च वेदविद्भिः सपूजितः धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः विपुलांसो महाबाहुः कम्बुग्रीवः शुभाननः गूढाजत्रुः समाम्रासुताम्राक्षो रामो देवी जनैः श्रुतः दुन्दुभिस्वननिर्घोषः स्निग्धवर्णः प्रतापवान् समः समभिविभक्ताङ्गो वर्णं श्यामसमाश्रितः प्रलम्बश्च त्रिसमस्त्रिषुजोन्नतः त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यशः चतुर्व्यङ्गस्त्रिशीर्ष्यवान् चतुष्कलश्च चतुर्लेखश्चतुष्टिश्च कुश्चस्तु समः चतुर्दशसमद्वन्द्वश्चतुर्दंशश्चतुर्गतिः मोहोष्टा हनुमानश्च पञ्चस्निग्धोष्टवंशवान् दशपद्मो दशबृहत् त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनोस्त्रिभिर्व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः भ्राता च तस्य द्वैमात्रः सौमित्रेरपराजितः अनुरागेण रूपेण गुणश्चैव तथाविधैः तावुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सकौ विचिन्वन्तौ महीं कृत्स्नामस्माभिरभिसङ्गतौ त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धरां ददर्श तु मृगपतिं पूर्वजेनावरोपितं ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भर्यार्त्रमासीनं सुग्रीवं प्रियदर्शनं वयं तु हरिराजं तं सुग्रीवं सत्यसङ्गरं परिचर्यास्महे राज्यात् पूर्वजेनावरोपितं ततस्तौ चीरवसनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ सतौ दृष्ट्वा नरव्याघ्रौ धन्विनो वानरषभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरं तावहं पुरुषव्याघ्रौ सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञात तत्त्वार्थौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य देशं प्रापितौ पुरुषशभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसंलापाद्भृशं प्रीतिरजायत तत्र तौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तं ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्रात्रा निरस्तमुपरो तेजसा ततस्त्वान्नाशजं शोकं रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय निवेदयत् स श्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः
तदासीन्निष्प्रभोत्यर्थं ग्रहग्रस्त इवांशुमान् ततस्त्वद्गात्र शोभीनि रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीया हरियूथपाः संहृष्टा दर्शयामासुर्गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् विगतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितं पश्यतस्तानि रुदतास्ताम्यतश्च पुनः पुनः प्रदीपयन् दाशरथे स्थानि शोकहुताशनं शयितं चाचिरं तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रादुत्तापितः पुनः तानि दृष्ट्वा महार्हाणि दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे सन्न्यवेशयत् स तावदर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानम् अग्न्यगारामिवाग्नयः तावदर्शनशोकेन राघवः परिचाल्यते महता भूमिकम्पेन महानिव शिलोच्छयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन्नरतिमाप्नोति त्वामपश्यन् नृपात्मजे स त्वामनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रा बान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवा कुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं प्रति ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वालियुधि निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वक्षर्हरिसङ्घानां सुग्रीवमकरोत्पतिं रामसुग्रीवयोरैक्यं देव्यैवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमिहागतं स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दश महाबलान् आदिष्टावानरेन्द्रेण सुग्रीवेण महौजसा अद्रिराजा प्रतीकाशाः सर्वतः प्रस्थिता महीं ततस्तु मार्गमाणास्ते सुग्रीववचनानुगाः चरन्ति वसुधां कृस्तां वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलास्त्रिभागबलसंवृतः तेषां नो विप्रनष्टानां विन्ध्ये पर्वतसत्तमे भृशं शोकपरीतानामहोरात्रगताः गणागताः ते वयं कार्यनैराश्यात् कालस्यातिक्रमेण च भयाश्च कपिराजस्य प्राणां त्यक्तुं व्यवस्थिताः विचित्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाध्या पदं देव्याः प्राणां त्यक्तुं व्यवस्थिताः ततस्तस्य गिरेर्मूर्ध्नि वयं प्रायमुपास्महे दृष्ट्वा प्रायोपविष्टांश सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मग्नः पर्यदेवयदङ्गदः तव नाशं च वैदेही वालिनश्च तथा वधं प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां नः स्वामि सन्देशान्निराशानां मुमूर्षितां कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदार्यः
सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपादिदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वाच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथया तस्या जनस्थाने महद्वधं रक्षसा भीमरूपेण त्वामुद्दिश्य यथा तथं जटायुषो वधं श्रुत्वा दुःखितः सोरुणात्मजः त्वामाह सामवरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पातेः प्रीतिवर्धनम् अङ्गदप्रमुखाः सर्वे ततः सम्प्रस्थिता वयं विन्ध्यादुत्थाय सम्प्राप्ताः सागरस्यान्तमुत्तरं त्वद्दर्शनकृतोत्साहा हृष्टस्तुष्टः प्लवङ्गमाः अङ्गदः प्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीत्वा स्वदर्शन समुत्सकाः अथाहं हरिसैन्यस्य सागरं प्रेक्षसेदतः व्यवधूया भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वं चाशोकपरिप्लुता एतत्ते सर्वमाख्यातं यथावृत्तमनिन्दिते अभिभाषस्व मां देवी दूतो दाशरथेरहं तं मां रामकृतोद्योगं तन्निमित्तमिहागतं सुग्रीवसचिवं देवी बुध्यस्वपवनात्मजं कुशली तव काकुत्स्थः सर्वशस्त्रभृतां वरः गुरोराराधने युक्तो लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवी भर्तुस्तव हिते रतः मेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयामसहायेनाश्चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविजयैषिणा दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनशोचताम् अपनेष्यामि संतापं तवाधिगमशंसनात् दिष्ट्या हि मम न व्यर्थं देवी सागरलङ्घनं प्राप्स्यम्यहमिदं दिष्ट्या त्वद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वामभिपत्स्यते समित्रा बान्धवं हत्वा रावणं राक्षसाधिपं माल्यवान्नाम वैदेही गिरीणाम उत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थे नदीपतेः पुण्ये सम्बसादनमुद्धरत् तस्याहं हरिणः क्षेत्रे जातो वा तेन मैथिली हनुमानिति विख्यातो लोके स्वे नैव कर्मणा विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणाः अचिराद्राघवो देवी त्वामितो नयिता नघे एवं विश्वासिता सीता हेतोभिः शोककर्षिता उपपन्नैरभिज्ञानैर्दूतं तममगच्छति अतुलं जगता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्म्याभ्यां मुमोचानन्दजं जलं चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभता विशालाक्ष्या राहो मुक्त इवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यथेति सा अथोवाच हनूमांस्तामुत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसि हि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सुरे संयति शम्बसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मिन् वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः। ओं तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे विश्वासोत्पादनं नाम 35 सर्गः।